सर्वेभ्यो नमो नमः। किरातार्जुनीय महाकाव्यस्य द्वितीये सर्गे कविः भारविः कथयति। सहसा विदधीत न क्रियाम् अविवेकः परमापदां पदम् वृणुते हि विमृश्यकारिणं गुणलुब्धा स्वयमेव संपदः। अर्थात विचारं विना कार्याणि न करणीयानि, अविवेकेन कृतानि कार्याणि आपत्तिं जनयति। मित्राणि, समृद्धयः गुणलुब्धाः भवन्ति, ताः सर्वदा गुणवन्तं विचारवन्तं च एव पुरुषं भजन्ते। यथा स्वयंवरे कन्या बहूनाम् आगतानां रागाणां मध्ये स्वगुणानुरूपं राजानम् एव वृणीते, तथैव अतः सम्यक् विचार्य एव कर्मणि प्रवर्तितव्यम्। अस्तु, नमो नमः।